कौसल्यासु प्रजा रामभूत्ता सञ्ज्ञा प्रवर्तते उत्तिष्ठ नरसा दुरा कर्तव्यम् दैवमाह्निकम् उत्तिष्ठतिष्ठ गोविन्दुत्तिष्ठगरुड्वजा उत्तिष्ठ कमलाकान्ता त्रैलाक्यम् मङ्गलम् कुरु उत्तिष्ठ गोविन्द बुद्धिष्ठ गरुड ध्वजा बुद्धिष्ठकलाकान्ता कैराज्यम् मङ्गलम् कुरु मातः समस्त जगताम् मधुकैद मक्षो विहारिणि मनाहर दिव्यमोर्ते श्रीस्वामिनिश्चित जन श्री वेङ्कटेश दयिते तव सुप्रभातम् प्रभातम् मातः समस्तगताम् मधुकैटभारे मक्षा विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थित जनप्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम् भवतु प्रभात भरविन्द लोचने भवतु प्रसन्नमुख चन्द्र मण्डले विधि शङ्करे म्रवनिताभिनर्चिते वृषकैलनापदयिते दयानि मनोहराणि

िजखड विभो तव सुप्रभातम् कीष प्रफुल्लतरसीरुह नारिकेलपोत ना द्रुवादि ना दिव्यगन्धैः सेताद्रिजखड विभो तव सुप्रभातम् उन्मील्य नेत्र युगमुत्तम पञ्चदस्थाः पात्रावशिष्टकदलीफलपायसानि भूत्वा सलीलभचनिषुकाः स्पठन्ति शतात्रिशरविभा तव सुप्रभातम् तन्त्रे प्रकर्षमधुरस्मदया विपञ्चा

निर्यात्युपान्तसरति कमलादरेभ्यः शेषादृशेखरविभो तव सुप्रभातम् योषा गणेन वरदध्नि विमध्यमाने घोषादय मन्थरति प्रघोषाः विदधते ेषादृशर विभा तव सुप्रभातम् पद्मे समित्र गतानि वर्गाः हर्तुम् निजम् पुवरजस्य निजाङ्गलक्ष्या धैरी बिभ्रति तीव्रणादम् तेषाद्रिजैखर विभा तव শ্রীমভীষ্ট লোকবন্ধ শ্রী শ্রীনিবাসগদ কদিন গৃহভুজি মূর্ শ্রীবংা জলপদ প্রভাত শ্রীম্নদা খিল লোকবন্ধ श्री स्निवा सदगद गदयई कदिनधा श्री दभता गृह भुज अंतर दिस्य बूर्ते सिवं तथा तलपते तव सुप्रभापम् श्री स्वामी पुष्करिणी का प्रभा निर्मलंगा तेजार्तिना हरविदिन्त सनन्तनाद्याः द्वारे वसन्ति वरवेत्महतात्ममाङ्गाः जीवेङ्कटा जलपदे तव सुप्रभाम् ీశతైల గరుడాల వెంకటాద్రియణ్రివృషభాద్రివృషాద్రిముఖ్యాఖ్యాన నిజం వదంతి శ్రీవేపటాతల పదే తమ సు हना जीना था बस अंजलि प्रवीणा जन्निज़ीर रदे था इवन कता तलाब देता वासु प्रभातम धाती सुते विहगना स्वाधिकारमहिमाधिकमध्वजन्ते जीवातालपते तव सुप्रभातम् सूर्यन्द्वमबुधवाग्भि काश्यसौ निर्ध चेतुरिषत्परिषत्प्रधानाः स्वदास दास चरमावधि दास दासाः ीवेङ्कटा दलपदे तवतु प्रभातम् तत्पादधूलिभरितस्फुलितात्मङ्गाः स्वर्गापवर्गनिरपेक्ष निदान्तरङ्गाः कल्पा गताकलनजा तु नम् लभन्ते श्रीवेङ्कटा दलपदे तवतु प्रभातम् पुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीम् परमाम् स्रजन्तः मस्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटादलपदे तव सुप्रभातम् श्रीभूमिनायकदयाधिगुणामृताब्धे भिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तकरुणादिभिरचिताङ्घ्रे श्रीवेङ्कटाजलपदे तव सुप्रभातम् श्रीपद्मनाभपुरुषात्ममासुदेव वैकुण्ठ माधवदनार्दन चक्रवाणे श्रीमत्प्रतिह करणागत पारिजात जीवङ्कदा जलपदे भवतु प्रभातम् कन्दर्पहर सुन्दर दिव्यमूर्खे कान्तपुटाम्बुरुह कुष्मललाल कल्याण निर्मल गुणागरदित्यकीर्ते जलपदे तव सुप्रभातम् मीरागृहकमखकोल नृसिंहवर्णिन् लामिन् तदस्वथ तपोधन रामकन्द्रा शाम् सदामय दुनन्दन वेङ्कटादलपते तव तु प्रभातम् एलालवङ्गघनतादसुगन्धि दीर्घम् लिव्यम् विज क्वति हमघटुपूर्णम् धृत्वाद्यवैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपदे तव सुप्रभातम् त्मानुदयति विकटानि सदोऽनुहाणि संको रजन्ति निनदैः कुभो विहङ्गाः श्री वै प्रवाः तव वेङ्कट सुप्रभातम् ब्रह्मा सन्तः समन्दरमुखास्तवयोगिवर्याः भवान्ति चेतव हि मङ्गलवस्तु हस्ताः तथा जलपते तव सुप्रभातम् लक्ष्मीनिवासनिरवज्रगुणैकसिन्धा संसारसागरधपत्तरदैकसेता महदा तवे वैभवक् भोग्य जीवाकटाचलव प्रभात लक्ष्मी निवास निरवुन सिंध संसारगरधपत्क महदा तवे वैभव भक्तभाग्य ङ्कटाचलपते तव सुप्रभातम् इत्थम् वृषा जलपते रिह सुप्रभातम् ये मानवाः प्रतिदिनम् पठितुम् प्रवृद्धाः तेषाम् प्रभात समये स्मृतिरङ्गभाजाम् प्रज्ञाम् परार्थ परमाम् Mas